वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्याहरति प्रोफेसर किशोरचंद्र पाठी। इदं त्रयोदशपत्रं लघुशब्देन्दुशेखरस्य कारकप्रकरणम् आश्रित्य चर्चा प्रचलति। अधुना नमः स्वस्ति स्वाहा स्वधा अलम वसत् योगाच्च इति सूत्रं समाश्रित्य व्याख्यानं क्रियते। आदौ पाठस्य मुख्यांशाः। नमः स्वस्ति इत्यस्य उदाहरणानि। नमस्करोति देवान् इत्यत्र कथं चतुर्थी न भवति इति शंका। अत्र समाधानम् उपपद विभक्तेः इति परिभाषा वाचनिकी। अलम् इति पर्याप्त्यर्थ ग्रहणं। मन्यकर्मणि इत्यस्य तात्पर्यं न त्वां तृणाय मेने इत्यस्य वाक्यस्य साधुत्व प्रदर्शनम्। आदौ उपक्रमः। नमः स्वस्ति स्वाहा स्वधा अलम वसत् योगाच्च इति सूत्रेण चतुर्थी विभक्ति विधीयते। इयं चतुर्थी विभक्ति उपपद विभक्ति। क्रियायाः संबंधो नास्ति। अत्र पदनिमित्तिका इयं विभक्ति। उपपद विभक्त्या संबंध सामान्यम् अवगम्यते। संबंध विशेष बोधस्तु प्रकरण पर्यालोचनेन ज्ञायते। कारक विभक्त्या तु कर्मादि संबंध विशेषस्य झटिति बोध भवति। अधुना सूत्रार्थः विवेच्यते। नमश्च स्वस्तिश्च स्वाहा च स्वधा च अलम च वसत् च इति विग्रहे इतरेतर योग द्वंद्व समासे नमः स्वस्ति स्वाहा स्वधा अलम वसड़ा तेषां योगः नमः स्वस्ति स्वाहा स्वधा अलम वसत् योगः तस्मात् इति। चतुर्थी संप्रदाने इति सूत्रात् चतुर्थी पदम् अनुवर्तते। योग शब्दस्य प्रत्येकं संबंधः। अतः एभिः षड्भिः पदैः योगे चतुर्थी विभक्तिः विधीयते। नमनं नमः। स्वस्ति शब्दो अव्ययम्। मंगलार्थको यम शब्दः। स्वाहा हुतभृक् प्रिया। स्वधा पितृदाने। अलम शब्दः अनेकार्थः। अलम भूषण पर्याप्ति शक्ति वारण वाचकात्। अत्र तु पर्याप्त्यर्थकस्य अलम शब्दस्य ग्रहणं भवेत्। देवहविर्दाने वसट् इति। अस्य सूत्रस्य उदाहरणं प्रस्तूयते। नमः पदस्य उदाहरणं हरये नमः। हरिम् उद्दिश्य नमस्कारो विधीयते। हरि संबंधी नमस्कारः। अत्र प्राप्तां षष्ठीं बाधित्वा चतुर्थी विभक्तिः विधीयते। अत्र नमः पद योगे नमः स्वस्ति स्वाहा स्वधा अलम वसत् योगाच्च इति सूत्रेण हरि शब्दस्य चतुर्थी विभक्तिः। स्व अवधिक उत्कर्ष प्रकारक ज्ञानानुकूल व्यापारः नमस्कारः। नमस्कर्ता जानाति तद अपेक्षया श्रीहरिः उत्कृष्टः इति। स्वस्ति पदस्य उदाहरणं भवति प्रजाभ्यः स्वस्ति इति। स्वस्ति शब्द योगे प्रजाभ्यः इत्यत्र चतुर्थी विभक्तिः। कल्याणार्थक स्वस्ति शब्दो अव्यय संज्ञकः। भविष्य पुराणे स्वस्ति शब्दो अनव्ययोपि दृश्यते।
स्वः पदस्य उदाहरणं भवति अग्नये स्वाहा। अग्निदेवम् उद्दिश्य हविर्दानो मंत्रो विधीयते। स्वधा पदस्य उदाहरणं पितृभ्यः स्वधा। पितॄन् उद्दिश्य यत् विधिना दीयते तत्र स्वधा शब्दस्य प्रयोगः क्रियते। स्वधा शब्द योगे पितृशब्दात् चतुर्थी विभक्ति। अलम पदस्य उदाहरणं दैत्येभ्यो प्रभुः अलम। समर्थ इत्यर्थः। अलम पद योगे दैत्य शब्दात् चतुर्थी। वषट् पदस्य उदाहरणं इंद्राय वषट् इति। परमैश्वर्यवान् इंद्रः तम देवम् उद्दिश्य हविषोदानं तत्प्रीतये संपाद्यते यजमानेन। अत्र वषट् शब्द योगे इंद्र शब्दात् चतुर्थी। नमस्करोति देवान् इत्यत्र कथं चतुर्थी न भवति इति शंका गच्छति। नमस्करोति देवान् इति वाक्ये नमः पद योगे देव शब्दात् चतुर्थी विभक्ति ही स्यात्, किंतु अत्र द्वितीया विभक्तौ प्रयोगः भवति। अतएव कथं न चतुर्थी इति शंका आगच्छति। अत्र समाधानं क्रियते। नमस्करोति देवान् इत्यत्र क्रुधात्वर्थ नमस्कार क्रिया निरूपित फलाश्रयत्वात् देव शब्दस्य कर्म संज्ञा प्राप्ता। अतः द्वितीया विभक्ति। नमः पद योगे चतुर्थी प्राप्ता। उपपद विभक्तेः कारक विभक्तेर्वलीयसीति परिभाषया कारक विभक्तेः बलवत्वात् द्वितीया विभक्ति भवति। यतो हि द्वितीया भवति कारक विभक्ति, चतुर्थी भवति उपपद विभक्ति। नमस्करोति देवान् इत्यत्र उपपद परिभाषाश्रयणं न युक्तम् इति शंका उदेति। नमस्करोति देवान् इत्यत्र युगपत् द्वितीया चतुर्थ्योः प्राप्तिर्न भवति। नमः पदयोगे चतुर्थी प्राप्नोति। क्रुधात्वर्थ नमस्कारान्वय विवक्षया द्वितीया प्राप्नोति। युगपत् द्वयोः प्राप्ति अभावात् उपपद विभक्तेः कारक विभक्तिः वलीयसीति परिभाषाश्रयणं न युक्तम् इति शंका उदेति। अत्र समाधानं क्रियते। वस्तुतः नमस्कार रूपार्थः नमः पदवाच्यः क्रुधातुवाच्यश्च। नमः पदं द्योत्यतया वाच्यं, क्रुधातुः शक्यतया वाच्यः। अनयोः यानेव भेदः। निपातानां द्योतकत्वेन नमः पदस्य एव क्रुधात्वर्थ नमस्कार द्योतकत्वं, देव शब्दस्य एकदैव नमस्कार धात्वर्थ घटक नमः पदेन संपूर्ण नमस्कार रूप क्रियया च अन्वय सत्वेन विभक्ति द्वयस्य प्राप्तिर्संभवति। यदि यत्र नमः पदस्य एव नमस्कारार्थ प्रतिपादकत्वं तत्रैव चतुर्थी इति स्वीक्रियते। तर्हि नमस्करोति देवान् इत्यत्र चतुर्थी विभक्तेः प्राप्तिरेव नास्ति। उपपद विभक्तेः कारक विभक्तिर्वलीयसी इति अंतरंगमूलिका परिभाषा इति केचन वदन्ति। उपपद विभक्तेः कारक विभक्तिर्वलीयसी इति परिभाषा अंतरंगमूलिका इति
कयटेन प्रतिपादितम पूर्वं धातुः साधनेन युज्यते इति पक्षे क्रियाकारक संबंधस्य पूर्वोपस्थितित्वात् अंतरंगत्वम् तन्निमित्ता विभक्तेः क्रियाकारक भाव संबंध निमित्ता अंतरंगा अतः अंतरंगत्वात् कारक विभक्ति ही बलीयसी उपपदार्थेन यत्किंचित क्रियाकारक भाव मूलकः संबंधः वर्तते अतः उपपद विभक्ति संबंध निमित्ता विभक्ति बहिरंगा भवति। एतत् कथनं तो अंतरावंतरेण सूत्रे भाष्ये स्पष्टं भवति। तत्र हि भाष्ये अंतरा त्वां मां च कमंडलुः इत्यत्र द्वितीयापत्ति वारणाय अंतरावंतरेण युक्तानाम् अप्रधान वचनं कर्तव्यम् इति आशंक्य यदा प्रोक्तं न कर्तव्यम् इति आशंक्य तदा प्रोक्तं न कर्तव्यं तद्वचनम् उपपद विभक्तेः कारक विभक्तिर्वलीयसीति कमंडलुपदात् प्रथमा भविष्यति। सा च अंतरंगा क्रियाकारक संबंधस्य अंतरंगत्वात् उपपदार्थेन तु क्रियाकारक संबंधः इति तन्निमित्ता बहिरंगा विभक्तिः अतः अंतरंगत्वात् आदौ द्वितीया भवति ततः नमस्करोति देवानिति उपपत्तिः स्यात्। तदनन्तरं नमः पदार्थस्य देव पदार्थेन साकम् अन्वय विवक्षायां नमः स्वस्ति सूत्रेण चतुर्थी विभक्ति भवति। अतः युगपत् द्वितीया चतुर्थ्योः प्राप्त्यभावात् नमस्करोति देवान् इत्यत्र उपपद विभक्तेः इति न्यायस्य विषयता न भवति इति केचन प्रतिपादयन्ति। उपपद विभक्तेः कारक विभक्तेर्वलीयसी इति परिभाषा वाचनिकी इति केचन कथयन्ति। भाष्ये यं परिभाषा वचन रूपेण पठिता अतः इयं वाचनिकी एव। नमो वरिवश्चित्तंगः क्यचिति सूत्रे भाष्ये नमसः क्यच प्रत्यये द्वितीयानुपपद्यते अतः नमस्यति देवानिति प्रयोग न भविष्यति। यतोहि नमः शब्द योगे चतुर्थी विधीयते इति आशंक्य उपपद विभक्तेः कारक विभक्तिर्वलीयसी इति परिभाषया द्वितीया विभक्तेः विधानं कृतम्। सह युक्ते अप्रधाने इति सूत्रेपि सह युक्ते अप्रधान वचनार्थ अनर्थकम् उपपद विभक्तेः कारक विभक्तिर्वलीयस्त्वात् अन्यत्रापि इति भाष्ये उक्तम्। एवं च नमस्यति देवान् इत्यत्र नमः पदस्य नमस्कारार्थवाचकत्वात् इयं वाचनिकी। नमः स्वस्ति सूत्रे संबंध विशेषस्य अनुपादानात् उभयोः द्वितीया चतुर्थ्योः प्राप्तौ सत्यां परत्वात् चतुर्थी प्राप्ता। अतः उपपद विभक्तेः कारक विभक्तेर्वलीयसी इति परिभाषा स्वीकर्तव्या। यदि यं परिभाषा अंतरंगमूलिका स्यात् तदा भाष्यकारस्य द्वितीया विधानम् असंगतं स्यात्। अतः यं परिभाषा वाचनिकी न तु अंतरंगमूलिका इति नागेशस्य सिद्धान्तः। उपपद विभक्तेः कारक विभक्ति वलीयसी इति परिभाषा
प्रधान अप्रधान न्यायमूलिका इति केचन प्रतिपादयन्ति। उपपद विभक्तेः कारक विभक्तिर्वलीयसी इति परिभाषा प्रधान अप्रधान न्यायमूलिका इति। प्रधानीभूत क्रिया संबंध निमित्तकत्वेन कारक विभक्तिनां बलवत्वं स्वाभाविकम्। प्रधान अप्रधानयोः प्रधाने कार्य संप्रत्यये इति न्याय सिद्धम्। वस्तुतः एतन्मतं समीचीनं न प्रतिभाति। नमस्यति देवानित्यत्र नमस्पदार्थस्य नमस्य धात्वर्थस्य द्वयोः प्राधान्यं वर्तते। एवं च नमस्यति देवानित्यत्र चतुर्थी वारणाय अस्याः परिभाषायाः उपन्यासः कृतः भाष्यकृता। तस्य भाष्यस्य असंगतिः स्यात्। अतः इयं न्यायमूला परिभाषा नास्ति। अधुना कारक विभक्तित्वं निरूप्यते। कारक विभक्तित्वं च क्रियाजनकत्व समानाधिकरण कर्त्रादि षट्क अन्यतमार्थत्वम् इति नागेशेन उक्तम्। अर्थात क्रियाजनकत्वे सति कर्त्रादि षट्केषु अन्यतमत्वं कारक विभक्तित्वम्। नमस्यति देवान् नमस्करोति देवान् इत्यत्र क्रियाकारक भावेन अन्वितत्वात् कर्मत्वाधिकरणत्वात् कर्त्रादि षट्केषु कर्मणः वर्तमानत्वात् द्वितीया कारक विभक्ति। नमः योगे नमः स्वस्ति इति सूत्रेण विहिता चतुर्थी विभक्ति यद्यपि क्रियान्वय मूलिका तथापि कर्त्रादि षट्क अन्यतमार्थ अभावात् न कारक विभक्ति। पुत्रेण सहागतः पिता इत्यत्र प्रथमयाः कारक विभक्तित्वं नास्ति इति शंका। पुत्रेण सहागतः पिता इत्यत्र आगतः इति क्रियापदं वर्तते। अत्र अक्तप्रत्ययेन कर्ता उक्तः। यतोहि गमधातोः कर्तरि अक्तप्रत्ययो विहितः। कर्तृत्वस्य उक्तत्वात् कर्त्रादि षट्क अन्यतमादिकरणत्वाभावात् प्रथमयाः कारक विभक्तित्वं नास्ति इति शंका उदेति। अत्र समाधानं प्रस्तूयते। प्रथमयाः अपि क्रियाजनकत्वात् पुत्रेण सहागतः पिता इत्यादौ तृतीयां बाधित्वा उपपद विभक्तेः इति अनया परिभाषया पितृशब्दात् प्रथमा विभक्तिं साधयित्वा सह युक्ते अप्रधाने इति सूत्रे अप्रधान ग्रहणं प्रत्याख्यातं भाष्यकृता। प्रकृतस्थले यद्यपि अक्तप्रत्ययेन कर्तृत्वम् उक्तं तथापि अनुद्भूतकर्तृत्वं पितरि वर्तते एव। यथा द्वौ इति पदे द्विप्रकृतेः औप्रत्ययस्य च पृथक् पृथक् द्वित्वार्थः वर्तते। परन्तु द्वौ पदे द्वित्वस्य आवृत्तिः न भवति। तथैव देवदत्तः पचति इति वाक्ये तिङ् प्रत्ययस्य देवदत्त शब्दस्य च अर्थः कर्ता। परन्तु कर्तृद्वयस्य बोधो न भवति। देवदत्ता भिन्न एककर्ता इति बोध भवति। नमस्करोति देवान् इत्यस्य साधुत्व प्रदर्शनम्। स्वनिष्ठ उत्कृष्टत्व प्रकारक बोधः तदनुकूल व्यापारः नमस्कारः। स्वं नमस्कारकर्ता
तन्निष्ठः यः उत्कृष्टत्व प्रकारक बोधः अर्थात अयम मदपेक्षया उत्कृष्टः इति ज्ञान रूप फलाश्रयः देवः। अतः देवस्य कर्म संज्ञायां द्वितीया विभक्तिर्भवति। एवं च नमस्करोति देवानिति प्रयोगस्य उपपत्तिर्भवति। नमः पदस्य साक्षात् प्रभृतिगणे पाठात् अथवा ऊर्जादिगणे पाठात् तस्य गतिसंज्ञा भवति। तथा च नमस्पुरुषोः गत्वः इति सूत्रेण नमः पदस्य विसर्गस्य सत्वं भवति। एवं च नमस्करोति इति पदं निष्पन्नम्। अलम् इति पर्याप्त्यर्थग्रहणम् इति सिद्धान्तकौमुद्यां लिखितमस्ति। अस्याः पंक्तेः आशयम् उपस्थापयामि। सूत्रे अलम पदम वर्तते, तस्य योगे चतुर्थी विधीयते। परंतु न केवलम अलम पद योगे चतुर्थी अपितु अलम अर्थ पद योगेपि चतुर्थी इत्यर्थः। यद्यपि अलम शब्दस्य बहु अर्थाः सन्ति तथापि अत्र सूत्रे पर्याप्त्यर्थ का अलम शब्दः गृह्यते। अतः पर्याप्ति शब्द समानार्थक सर्व शब्दानाम् अत्र ग्रहणं नान्येषाम् इति व्याख्यानात् अनुमीयते। तेन दैत्येभ्यो हरिः अलम प्रभुः समर्थः शक्तः इति प्रयोगः साधुः। प्रभ्वादियोगे षष्ट्यपि भवति इति लिखितस्य आशयः। प्रभ्वादियोगे चतुर्थी षष्ठी च भवति। अत्रार्थे तस्मै प्रभवति स येषां ग्रामणिः इति पाणिनि सूत्रं प्रमाणम्। सूत्रकारस्य पाणिनेः प्रवृत्तिः एतद् ज्ञापयति। तस्मै प्रभवति संतापनादिभ्यः इति सूत्रे प्रभवति शब्दस्य योगे तस्मै इत्यत्र चतुर्थी विभक्तिः विहिता। एवं च स येषां ग्रामणिः इति सूत्रे ग्रामणी शब्द योगे येषाम् इत्यत्र षष्ठी विभक्तेः प्रयोगः कृतः पाणिनिना। अतएव शिशुपालबद्ध महाकाव्ये प्रभुवोर्भूषुर्भुवनत्रयस्य इति सिद्ध प्रयोग विहितः। प्रभुः बुभुषुः भुवनत्रयस्य इत्यत्र प्रभु शब्द योगे भुवनत्रयस्य इत्यत्र षष्ठी विहिता। सूत्रे चकार ग्रहणस्य फलं विविच्यते। अत्र सूत्रे चकारः पुनः विधानार्थः अर्थात बाधक बाधनार्थः। नमः प्रभृति शब्द योगे चतुर्थी एव स्यात् न तु अन्या कापि विभक्तिः इति बोधनाय सूत्रे चकार ग्रहणं कृतम्। शुभाशंसन रूप आशीर्वाद विवक्षायां चतुर्थी च आशिष्य जुष्म मद्र भद्र कुशल सुखार्थ हितैः इति सूत्रेण षष्ठी अपि विधीयते। नमः स्वस्ति इति सूत्रेण चतुर्थी एव भवति। अतः स्वस्ति गोभ्यो भूयात् इत्यत्र गोभ्यो इति पदे स्वस्ति योगे चतुर्थी प्राप्नोति षष्ट्यपि। परंतु चतुर्थी चाशिषि इति सूत्रं परत्वात् नमः स्वस्ति इति चतुर्थीं बाधित्वा षष्ठी प्राप्नोति गोशब्दात्।
परंतु नमः स्वस्ति इति सूत्रे चकार ग्रहणात् प्राप्तां षष्टिं पुनः बाधित्वा षष्टि संपादयति। अतः बाधक बाधनार्थम सूत्रे च ग्रहणं कृतम्। अधुना पाठस्य सारांशः उपस्थाप्यते। नमः स्वस्ति इति विधिसूत्रम्। नमः प्रभृति शब्दयोगे चतुर्थी विभक्ति विधीयते। यम चतुर्थी भवति उपपद विभक्ति। उपपद विभक्तेः कारक विभक्तेर्वलीयसी इति परिभाषा स्वीकृता। यम परिभाषा भाष्यकृता वचन रूपेण पठिता, अतः वाचनीकी। केषांचित् मते यम परिभाषा अंतरंगमूलिका, केषांचित् मते यम परिभाषा प्रधान अप्रधान न्याय मूलिका। वस्तुतः यम वाचनिकी इति सिद्धान्तः, अन्यथा भाष्य संगति स्यात्। नमस्करोति देवान् नमस्यति देवान् इत्यत्र कारक विभक्तेः बलवत्वात् द्वितीया भवति। नमः योगे चतुर्थी न भवति। क्रियाजनक मात्र विभक्तित्वं कारक विभक्तित्वं। पदम आश्रित्य उत्पद्यमाना विभक्तिः उपपद विभक्तिः। सूत्रे अलम पदेन पर्याप्ति शब्द समानार्थक शब्दानां ग्रहणम। प्रभु प्रभृति शब्द योगे षष्टि विभक्तिरपि भवति। प्रभु शब्द योगे चतुर्थी विधाने तस्मै प्रभवतीति पाणिनि सूत्रम प्रमाणम। षष्ठी विधाने स येषां ग्रामणः इति सूत्रम प्रमाणम। नमः स्वस्ति सूत्रे चकार ग्रहणम बाधक बाधनार्थम। अतः स्वस्ति गोभ्यो भूयात् इत्यत्र प्राप्तां षष्टिं बाधित्वा चतुर्थी विहिता। अधुना यत् अपरं सूत्रं वर्तते मन्य कर्मणि अनादरे विभाषा अप्राणिषु इति, तद्विषये चर्चा क्रियते। आदौ उपक्रमः। विधिसूत्रम् इदम् अनेन सूत्रेण विकल्पेन चतुर्थी विधीयते। कर्मणः स्थाने चतुर्थी भवति। दिवादिगणीय मन धातुः कर्मणि द्वितीया भवति। परन्तु अत्र सूत्रे तस्य कर्मणः द्वितीया चतुर्थी अपि भवति, किन्तु सर्वत्र न भवति। अनादरार्थ गम्यमाने प्राणि भिन्न अनविहित कर्मणि एव विकल्पेन चतुर्थी विधानाय पाणिनेः अयं प्रयासः। सूत्रार्थः उपस्थाप्यते। मन्यस्य कर्म मन्यकर्म तस्मिन् मन्यकर्मणि षष्ठी तत्पुरुष समासः। नवादरः अनादरः तस्मिन् अनादरे नय तत्पुरुष समासः। न प्राणिनः अप्राणिनः तेषु अप्राणिषु। अप्राणिषु नाम प्राणि भिन्नेषु। अनादरः इत्यत्र विरुद्धार्थकः नय, तेन तिरस्कारार्थकः स्वीकृतः, न तु आदराभावः इति। चतुर्थी संप्रदाने इति सूत्रात् चतुर्थी पदम् अनुवर्तते। तथा च प्राणिवर्जे मन धातोः कर्मवाचकात् शब्दात् तिरस्कार रूपार्थे प्रतीयमाने विकल्पेन चतुर्थी स्यात् इति सूत्रार्थः। चतुर्थी अभावे कर्मणि द्वितीया इति द्वितीया भवति। मन्य कर्मणि इत्यस्य तात्पर्यं विविच्यते। पाणिनीय व्याकरणे मन ज्ञाने मनु अवबोधने इति धातु द्वयम् अस्ति। मन ज्ञाने इति दिवादिगणीय धातु, मन अवबोधने इति
तनादिगणीय धातु सूत्रे मन्य इति स्यन् विकरण घटित निर्देशः कृतः दिवादिभ्यः स्यन् इति सूत्रेण दिवादिगणे पठितेभ्यः धातुभ्यः स्यन् विधीयते तेन अत्र दिवादिगणीय मन धातुः गृह्यते अतः दैवादिक मन धातु योगे अनेन सूत्रेण विकल्पेन चतुर्थी भवति मन्य कर्मणि इत्यस्य दैवादिक मन धातुः यत् कर्म तस्मिन् इत्यर्थः सूत्रस्य उदाहरणं प्रस्तूयते न त्वां तृणं मन्ये तृणाय वा इति तृणं भवति पशूनां भोजनकर्म अहं त्वां तृणं पशुखाद्यत्वात् अतीव तुच्छं वस्तु तृणम् अपि न मन्यते इति अर्थः अनेन तिरस्कृतिः प्रतीयते तृणं प्राणिभिन्नं वर्तते मन धातुः कर्मद्वयम् अस्ति तृणं त्वामिति अत्र वाक्ये त्वां यद्यपि मन धातुः कर्म किन्तु तत्र तिरस्कारार्थः न गम्यते अतः युष्मत्पदे चतुर्थी न भवति अतः तृणशब्दात् मन्य कर्मणि अनादरे इति सूत्रेण चतुर्थी विभक्ति भवति पक्षे कर्मणि द्वितीया तृणम् इति चतुर्थी विधाने अहं त्वां तृणाय मन्ये इति द्वितीया विधाने तु अहं त्वां तृणमन्ये इति वाक्यद्वयं सिद्धम् तृणाय मत्वा रघुनन्दनोऽपि इत्यत्र कथं चतुर्थी इति शङ्कायाति तिरस्कारार्थे प्रतीयमाने मन धात्वर्थ क्रिया निरूपित कर्मणि चतुर्थी भवति अत्र तिरस्कार रूपार्थबोधाभावात् कथं चतुर्थी विहिता इति शंका आगच्छति अत्र समाधानं क्रियते तृणाय मत्वा रघुनन्दनोऽपि बाणेन दक्षः प्रधानात् निरास्यत् इति हट्टिकाव्ये वर्तते अत्र तृणाय मत्वा इति चतुर्थी विभक्तेः प्रयोगः कृतः वस्तुतः अत्र नयः अध्याहारं विधाय चतुर्थी विभक्तेः प्रयोगः कृतः अथवा स्यन् विकरणस्य अविभक्तित्वेन तृणाय मत्वा इति भट्टि प्रयोगः संगच्छते न त्वां तृणाय मेने इति वाक्यस्य साधुत्वं प्रदर्श्यते अत्र सूत्रे स्यन्निर्दिष्टस्य मन धातोः उपदेशः कृतः एवं च स्यन् दिवादेः उपलक्षणमात्रम् अर्थात् न केवलं सार्वधातुकस्य ग्रहणम् अपितु अर्धधातुकस्य लीट् लकारस्यापि ग्रहणं स्यात् अतः लीट् लकारे मन धात्वर्थ क्रिया निरूपितस्य कर्मणः चतुर्थी भवति एवं च न त्वां तृणाय मेने इति प्रयोगः साधुः न त्वां तृणं मन्ये इत्यत्र चतुर्थ्यभावः प्रदर्श्यते न त्वां तृणं मन्ये अहम् इति वाक्ये तनादिगणीयः मन धातुः वर्तते केवलं दिवादिगणीय मन धातु योगे एव चतुर्थी भवति अतः तनादिमनु धातु योगे चतुर्थी न भवति किन्तु कर्मणि द्वितीया इति द्वितीया भवति नौ काक अन्न शुक शृगाल वर्जेषु इति एकं वार्तिकं वर्तते अस्य वार्तिकस्य अर्थः उपस्थाप्यते प्रकृतसूत्रे अप्राणिषु पदसामर्थ्यात् न त्वां स्वानं शूने वा मन्ये इति वाक्यस्य उपपत्तिः न संभवति यतो हि प्रकृतवाक्ये प्राणिरूपकर्मणा तिरस्कारः गम्यते अतः
अप्राणिषु इति पदम अपनीय नौ काक अन्न शूक श्रुगाल वर्जितेषु इति वाच्यम इति वार्तिकम स्वीकृतम। अर्थात नौ काक अन्न शूक श्रुगाल इति पंच शब्दान विहाय मन्य धातोः कर्मणि चतुर्थी स्यात् इति वार्तिकार्थ। तेन न त्वां स्वानं सुनि वा मन्वे इति प्रयोगः साधु। एवं प्रकारेण सूत्रं व्याख्यातम्। अधुना पाठस्य सारांशः उपस्थाप्यते। मन्यकर्मणीति विधिसूत्रम् अनेन सूत्रेण विकल्पेन चतुर्थी विधीयते। अत्र अनादर शब्दस्य तिरस्कारार्थः अत्र स्यनानिर्देशात् दिवादिगणीय धातुः गृह्यते, तनादिगणीय मनधातुः न गृह्यते। अतः न त्वां तृणं मन्वे इत्यत्र द्वितीया भवति इति सम्।